इंद्रो विश्वस्य राजति। ओम प्रचंड चंडी त्रिसती नवमं मदलेखास्तवकम् वंदे वासवशक्तेः पादाब्जं प्रियभक्तं प्रातः भास्कर रक्तं पापध्वंसनशक्तम् हुंकारानलकीलादग्धारातिसमूकं विद्युद्भासुरवीक्षा निर्धूताश्रितमोघम् देवस्त्रीनिडलेन्दुज्योत्स्नालालितपादां मेघश्रेण्युपजीव्य श्रोत्राकर्षकनादाम् दीप्तां भास्करकोटिच्छायामिव मग्नां गात्रालम्बिविनैव क्षौमं किञ्चिदनग्नाम् कण्ठे कल्पितहारां मुण्डानां शतकेन ज्ञेयामूल्यरहस्यां निर्व्याजं भजकेन स्वर्गस्य क्षितिपालं पश्यन्तीं प्रणयेन धुन्वानां विबुधानां भीतिं सक्तसयेन शक्तीनामधिराग्निं मायानामधिनाथां चण्डां कामपि चण्डीं गायाम्यद्भुतगाथाम् भिद्वा मस्तकमेतत्पादाघातबलेन आविश्याखिलकायं खेलत्पावनलीलम् वेगेनावतरत्ते तेजो नासितपासां चण्डे चण्डि समस्तं गोप्यं भासयतान्मे अन्तः किञ्च बहिस्ते मातर्दारितमस्ते मायावृत्य समन्तात्तेजः कर्म करोतु इन्द्राणीकलया यत्कृत्ता मा विसदुग्रा सख्यं वण्डयितुं तद्धृश्यं केन बुधेन प्राणप्रीतशरीराण्यावेष्टुं प्रभवन्तः भेतालास्तव भृत्याश्चण्डे चण्डिचरन्तः छिन्नां सम्प्रविशन्ति वज्रेश्वर्यतिशक्ता निःशेषैरतिभीमैर्भेतालैरभिषिक्ता भेतालाकपरमुग्रास्त्वं तेष्यप्यधिकोग्रा तस्मादाकुरयित्वां चण्डामीश्वरि चण्डीम् आसीद्घातयितुं त्वां सादोर्धीर्जमदग्नेः भेतालप्रभुसर्गायोल्लङ्घ्यैव निसर्गम् आदेष्टा समवित्तो हन्ता सात्विकमौलिः वध्वा निश्चलसाध्व्याः सोच्चेतश्च कदाका निर्यद्रक्तकणेभ्यः कण्ठात्ते भुवि जाताः मार्याद्यामयबीजीभूतस्तम्भविशेषाः कारागारनिवासान्माघिष्यत्यधिपस्य जाता भार्गवशङ्का हत्यायास्तव मूलम् सत्यं तेऽम्बचरित्रं भट्टः कोऽपि निगुह्यः त्रातुं यादवकीर्तिं मिथ्याहेतुमवादीत् अन्यागारनिवासे हत्यात्यागहुताहो स्त्रीणां चेत्परुषं दिग्भावं पूरुषजातेः स्वातन्त्र्यं वनितानां त्रातुं मातरधीशे दूरीकर्तुमपारं दैन्यं पञ्चमजातेः धर्मव्याजमधर्मं भूलोके परिहर्तुं वेदाध्ये च गभीरे सन्देहानपि कर्तुं घोरं वर्णविभेदं कर्तुं च स्मृतिशेषम् उल्लासं मतिशक्त्योर्मह्यं देहि महान्तम् योगं मे विषयारि निर्मूलं परिमाष्टुं श्रीमातः कुरु चित्तं कारुण्येन निदेष्टुम् चण्ड्याश्चण्डतमायाश्चित्तं संयममत्तं भूयः संवदयन्तां हैरम्भ्यो मदलेखाः इति नवमं मदलेखास्तबकं सम्पूर्णम्। ॐ प्रचण्डचण्डी त्रिसती दशमं पद्यावक्त्रस्तबकम्।
इन्द्राण्याः परमां शक्तिं सर्वभूताधिनायिकां प्रचण्डचण्डिकां देवीं छिन्वमस्तां नमाम्यहम्। इन्द्राण्याः शक्तिसारेण प्रादुर्भूते परात्परे प्रचण्डचण्डिवज्रात्मन्वैरोचनि नमोऽस्तु ते। त्वं विश्वधात्रिवृत्रारेरायुधस्याधिदेवता सर्वप्रचण्डभावानां मध्ये प्रकृतितः परा। सर्वस्मिन्नपि विश्वस्य सर्गे नर्गलविक्रमे त्वत्तश्चण्डतमो भावो न भूतो न भविष्यति। तटितः शक्तिसारेण वज्रं निर्मितमायुधम् अभूतद्विनयद्दैवं तटिदेव निजांसतः। पर्वतश्च पुलोमा च स जलोऽयं घनाघनम् पार्वतीति तटिद्देवीं पौलोमीति च तद्विदुः। शैवानां भाषया देवी त्वं तटिद्देवि पार्वती इन्द्राणां भाषया मातः पौलोमी त्वमनामये। पूर्वेषां दयितः शब्दो दुर्गेति दुरितापगे प्रचण्डचण्डिका शब्द उत्तरेषामतिप्रियः। वैष्णवानां गिरा देवी योगमाया त्वमद्भुता वाचा हैरण्यगर्भाणां सवित्रित्वं सरस्वती। दधाना भुवनं सर्वं व्यापिका पद्विवर्जिता तटिच्च शब्दायते व्योम्नि प्राणिष्वपि विराजते। प्रचण्डचण्डिका सेयं तटित्सूक्ष्मेण तेजसा विश्वस्मिन्नखिलान् भावान् मातानुभवति स्वयम्। भावानामनुभूतानां वाक्यत्वेनावभासनम् भवत्यव्यक्तशब्दे स्याः सर्वविज्ञानसेवधौ। यदि सा सर्वजगतां प्राणश्चेतश्च सेमुषी प्राणचेतो मनीषाणां तस्याः को नाम संशयः। प्राणन्ती चिन्तयन्ती सा राजन्ती च विहायसी तटिच्छब्दायमाना च देवी विजयतेतराम्। स्वेच्छया दधती रूपं मोहनं कीर्त्यते सची प्रचण्डचण्डिका गीता बिभ्राणा भीषणं वपुः। पिण्डे कुण्डलिनी शक्तिः सैव ब्रह्माण्डचालिका निद्रादिजडदेहेषु योगिदेहेषु खेलति। एषा वैरोचनी दुर्गा ज्वलन्ती तपसा परा समुल्लसति यस्यान्तः स जीवन्नेवमुच्यते। योगिनो बोधयन्ति मां योगेन नियतव्रताः सर्वार्पकस्य देहे सा स्वयमेव समुल्लसेत्। शरीरशक्तिमात्रस्य योगी सञ्चालको भवेत् भाग्यशारीरशक्त्यस्तु योगो नानुग्रहं विना। चण्डनारीश्वरूपेण तटिद्रूपेण चाम्बरे पिण्डे कुण्डलिनी तन्वाच्चरन्ती देवि रोचसे। मस्तकस्थानमनसो महादेवि विनाशनात् रेणुकायामुतावेशात् कृत्तमस्तेऽधिते पदम्। यदा विशस्त्वमुग्रेऽम्बरेणुकामुग्रतेजसा तदा पृथग्महाशक्तिः साव्यक्तिः समपद्यत। व्यक्तीनां दुर्जनघ्नीनां त्वत्तेजो भागजन्मिनां बहुत्वेऽपि त्वमेकैव मूलशक्तिः सनातनी।
उपायमभिधायाम्बा विषयादिविदारणे प्रचण्डचण्डिका देवी विनयत्वङ्घ्रिसेविनम् रमयन्तामुपश्लोकयन्त्यो यान्त्यो कृदन्तरम् पद्यावक्राणि पापग्निमेतानि छिन्नमस्तकाम् इति दशमम् पद्यावग्रस्तवकम् सम्पूर्णम्। ॐ प्रचण्डचण्डी त्रिशती एकादशम् उपजातिस्तवकम्। मेरूपमानस्तनभारतां तां शक्रस्य लीलासहचारिणीं तां हर्तुं समूलं हृदयस्य मोहं प्रचण्डचण्डीमभिवादयेऽहम्। वेदादिबीजं जलजाक्षजाया प्राणप्रियासीतमयूखमौलेः कन्तुर्विधातु हृदयाधिनाथा जलं चकारोदगनेन युक्तः। तोयं पुनर्द्वादशवर्णयुक्तं त्रयोदशेनादयुतः कृशानुः तालव्यवर्गप्रथमो नकारस्ततश्चतुर्दशस्वरसंप्रयुक्तः। एकादशेनादयुतः समीरकः सषष्ठबिन्दुः सरणिं सुराणाम् तदेव बीजं पुनरस्त्रमन्ते कृपीटयोनेः मनसोऽधिनादा। विद्यात्रियं सप्तदशाक्षराढ्या स्वयं महाकालमुखोपदिष्टा गोप्यासु गोप्यासु हृदैरवाप्या षष्ठी विनुत्या परमेष्टिनापि स्थाने सहस्रच्छदसायकस्य पुनर्यदीशानमनोधिनाधा सर्वार्धतः सप्तदशाक्षरोऽन्यः प्रचण्डचण्डीमनुरुत्तमः स्यात्। वेदादिबीजेन विहीनमाद्यं पुनर्भवानी वियुतं द्वितीयम् मन्त्रावुभौ षोडशवर्णयुक्तौ प्रचण्डचण्ड्याः पविनायिकायाः। मन्त्रे तृतीये यदि कूर्चबीजं स्थाने रतेर्जीवितवल्लभस्य मन्त्रोपरः षोडशवर्णयुक्तः प्रचण्डचण्ड्याः पटुशक्तिरुक्तः। अयं हरेर्वल्लभया विहीनो मन्त्रोपरः पञ्चदशाक्षरः स्यात्। क्रोधश्च सम्बोधनमस्त्रमग्नेः सीमन्तिनी चेति धरेन्दुवर्णः। धेनुः कृशानोर्हृदयेश्वरी च प्रचण्डचण्डीमनुरग्निवर्णः। एकैव धेनुः सुरराजशक्तेरेकाक्षरः कश्चन मन्त्रराजः। एतेषु तन्त्रप्रणुतेषु भक्तो मन्त्रं नवस्वन्यतमं गृहीत्वा यः संश्रयेताश्रितकामधेनुं प्रचण्डचण्डीं स भवेत्कृतार्थः। वेदादिरम्भोरुगनेत्रजाया मायाङ्कुशब्रह्ममनोधिनादाः। इतीयमं व्याजरतिं जपं तं पञ्चाक्षरी रक्षति रेणुकायाः। ऋष्यादिसङ्कीर्तनमेषु मास्तु कराङ्गविन्यासविधिश्च मास्तु मूर्तिं यथोक्तामुत दिव्यतत्त्वं ध्यात्वा जपेत् सिद्धिरसंशयं स्यात्। नाभिस्तशुक्लाब्जगसूर्यबिम्बे संसक्तरत्यम्बुजबाणपीठे स्थितां पदे नान्यतरेण सम्यगुक्षिप्तदीप्तान्यतराङ्घ्रिपद्माम् दिगम्बरामर्कसहस्रभासमाच्छादितां दीधितिपञ्जरेण कण्ठस्थलीभासुरमुण्डमालां लीलासखीं देवजनाधिपस्य छिन्नं शिरः कीण्डकचं दधानां करेण कण्ठोद्गतरक्तधाराम्
धारात्रये तत्र च मध्यधारां करस्तवक्रेण मुदा पिबन्तीम् पार्श्वे सखीं भासुरवर्णिनीं च पार्श्वान्तरे भीषणढाकिनीं च अन्ये पिबन्त्यावसृगम्बुधारे निरीक्षमाणामतिसम्मदेन भयङ्कराहीश्वरबद्धमौलिं ज्वलद्युगान्तानलकीलकेशीं सुरत्प्रभाभासुरविद्युदक्षीं चण्डीं प्रचण्डां विदधीतचित्ते गुञ्जाफलाकल्पितचारुहारा शीर्षे शिखण्डं शिखिनो वगन्ति धनुश्च बाणां दधती कराभ्यां सारेणुकावल्कलभृद्विचिन्त्या तटिज्झरीं कामपि सम्प्रपश्यन्नाकाशतः सर्वतनौ पतन्ति मौनेन तिष्ठेद्यमिनां वरिष्ठो यद्येतदम्बास्मरणं प्रशस्तम् दृश्यानशेषानपि वर्जयित्वा दृष्टिं निजां सूक्ष्ममखस्वरूपां निभालयेद्यन्मनसा वरीयानन्योऽयमम्बास्मरणस्य मार्गः विना प्रपत्तिं प्रथमो न सिद्ध्येन्मार्गो न योः केवलभावनातः हृदि स्थले योगबलेन चित्तेन्निष्ठां विना सिद्ध्यति न द्वितीयः आरम्भ एवात्र पदोर्विभेदः फलेन भेदो रमणो यथाः स्थितौ धियो हस्तगता प्रपत्तिः प्रपत्तिसिद्धौ सुलभैव निष्ठा अपायमेकं विषयारिनाशविधौ विधायावगतं ममाम्बा कृत्वा समर्थं च निजानुकम्पां प्रचण्डचण्डी प्रदयत्वपाराम् सध्यानमार्गां वरमन्त्रकल्पं प्रचण्डचण्ड्या परिकीर्तयन्त्यः भवन्तु मोदातिशयाय शक्तेरुपासकानामुपजातयो नः इति एकादशस्तबकम् उपजातिस्तबकं सम्पूर्णम्। ॐ प्रचण्डचण्डी त्रिशती द्वादशं नाराजिकास्तबकम् वीर्ये जवे च पौरुषे योषापि विश्वतोऽधिका मां पातु विश्वचालिका माता प्रचण्डचण्डिका शुद्धाचितिस्ततः पुरा पश्चान्नभस्शरीरिका योषातनुस्ततः परं माता प्रचण्डचण्डिका पारे परात्मनः प्रमाखे शक्तिरुत्तमोत्तमा पिण्डेषु कुण्डलिन्यजा माता प्रचण्डचण्डिका नाके विलाससेवधिर्नालीकलोचना सचि प्राणप्रकृष्टविष्टपे माता प्रचण्डचण्डिका एकस्य सा महेन्दिरा देवी परस्य कालिका अस्माकमुज्ज्वलानना माता प्रचण्डचण्डिका राजीवबान्धवो दिवग्रादिन्यपारपुष्करे अग्निर्मनुष्यविष्टपे माता प्रचण्डचण्डिका तेजः समस्तपाचकं चक्षुः समस्तलोककं चित्तः समस्तचिन्तकं माता प्रचण्डचण्डिका द्यौस्तेजसं महानिधिर्भूमिश्च भूतधारिणी आपश्च सूक्ष्मबीजयो माता प्रचण्डचण्डिका निर्बाहुकस्य साकरो निर्मस्तकस्य सा मुखम् अन्धस्य सा विलोचनं माता प्रचण्डचण्डिका पाणिं विना करोति सा जानाति मानसं विना चक्षुर्विना च वीक्षते माता प्रचण्डचण्डिका
हस्तस्य हस्त उत्तमश्चित्तस्य चित्तमद्भुतम् नेत्रस्य नेत्रमायतम् माता प्रचण्डचण्डिका सा भारती मनीषिणाम् सा मानसम् महात्मनाम् सा लोचनम् प्रजानताम् माता प्रचण्डचण्डिका शक्तिः समस्तबाधिका युक्तिः समस्तसाधिका शक्तिः समस्तचालिका माता प्रचण्डचण्डिका छिन्नापि जीवधारिणी भीमापि शान्तिदायिनी योषापि वीर्यवर्धिनी माता प्रचण्डचण्डिका माहेन्द्रशक्तिरुत्तमा सूक्ष्मापि भारवत्तमा सातापि तेजसा तथा माता प्रचण्डचण्डिका पुत्रेण कृत्तमस्तका माविश्य रेणुकातनुम् साखेलतिक्षमातले माता प्रचण्डचण्डिका मामुग्रपापकारिणी सर्वप्रपञ्चधारिणी पायादपायतोऽखिलान् माता प्रचण्डचण्डिका इन्द्रे सुरारिहर्तरि त्रैलोक्यभूमिभर्तरि भक्तिं तनोतु मे परां माता प्रचण्डचण्डिका निष्ठामनस्य चालितां श्रेष्ठां धियं च सर्वगां गीतासुरैर्ददातु मे माता प्रचण्डचण्डिका सत्यां गिरां ददातु मे नित्यां करोतु च स्थितिं दूताखिलाशु संहतिर्माता प्रचण्डचण्डिका सर्वं च मे कृताकृतं कर्माग्र्यमल्पमेव वा सम्पूरयत्वनामया माता प्रचण्डचण्डिका तेजोझरस्य रूपया भूयाद्धृतस्य धारया विश्वावभासिकेह मे माता प्रचण्डचण्डिका सामिल्पमर्त्यतास्थितं हत्वा धमामकं कृतिम् आक्रम्य भातु मे तनुं माता प्रचण्डचण्डिका आत्मारिनासने विधिं सा मे विधाय वत्सला सर्वं दुनोतु संशयं माता प्रचण्डचण्डिका एताभिरुत्तमं सुभिर्नाराचिकाभिरीश्वरि सन्तोषमेतु वर्धतां माता प्रचण्डचण्डिका इति श्रीभगवन्महर्षिरमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोर्गणपते कृता प्रचण्डचण्डी त्रिशती सम्पूर्णम् इन्द्रो विश्वस्य राजति